एकादशस्कन्धः अथ द्वितीयोऽध्यायः। रागं हंसध्वनि। श्रीशुक उवाच गोविन्दभुजगुप्तायां द्वारवत्यां कुरुद्वः अवासी नारदो वीक्ष्णं कृष्णोपासनलालसः कोणुराजन्निन्द्रियवान् मुकुन्दशरणाम्बुजं न भजेत् सर्वतो मृत्युर्पास्यं ममनोत्तमैः तमेकदा तु देवर्षिं वसुदेवो गृहागतम् अर्चितं सुखमासीनम् अभिवाद्येदमब्रवीत्। वसुदेव उवाच भगवन् भवतो यात्रा स्वस्तये सर्वदेहिनां कृपणानां यथा पित्रोः उत्तमश्लोकवत्पनां भूतानां देवचरितं दुःखाय च सुखायैव हि साधूनां त्वादृशाच्युतात्मना भजन्ति ये यथा देवान् देवा अपि तथैव तान् च एव कर्म सचिवाः साधवो दीनवत्सलाः ब्रह्मन् तथापि पृच्छामो धर्मान् भागवतं तव याच्छ्रुत्वा श्रद्धया मर्त्यो मुच्यते सर्वतो भयात् अहं किल पुरानन्तं प्रजार्तो भुवि मुक्तिदम् अपूजयन्न मोक्षाय मोहितो देवमाया यथा विचित्रव्यसनात् भवद्भिर्विश्वतो भयात् मुच्ये महि अञ्जसैवादाददान श्रादिसुव्रत। श्रीशुकोवाच राजन्नेवं कृतः प्रश्नो वसुदेवेन धीमता प्रीतस्तमाह देवर्षिः हरे संस्मारितो गुणैः नारद उवाच सम्यगेतद्यवसितं भवता सात्वदर्शम यत्पृच्छसे भागवतान् धर्मान् स्वं विश्वभावनान् श्रुतोऽनुपठितो ध्यात आदृतो वानुमोदितः सद्यः पुनाति तद्धर्मो देव विश्वद्रुहोऽपि त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवानद्य देवो नारायणो मम अत्रापि उदाहरन्ति मम विधिगासं पुरातनम् आर्षभाणां च संवादं विदेहस्य महात्मनः प्रियव्रतो नाम सुतो मनोस्वायम्भुवस्यः तस्याग्निद्रस्ततो नाभिः ऋषभः तत्सुतस्मृतग तमाहुर्वासुदेवांशं मोक्षधर्मविवक्षया अवतीर्णं सुतशतं तस्यासीत् ब्रह्मपारगम् तेषां वै भरतो ज्येष्ठः नारायणपरायणः विख्यातं वर्षमे तद्यन्नाम्ना भारतमद्भुतं सबुक्तभोगां त्यक्त्वे मां निर्गतः तपसा हरिम् उपासीनः तत्पदवीं लेभे वै जन्मविस्त्रिभिः तेषां नवनवद्वीप पतयोऽस्य समन्दतः कर्णतन्त्रः प्रणेतार एकाशीतिर्द्विजातयः नवा भवन्महाभागा मुनयो ह्यर्थसंशिनः श्रवणा वातरशनात्मविद्याविशारदा कविः हि हरिरन्तरिक्षः प्रबुद्धः पिप्पलायनः हारिणोत्रः अतद्रुमिरः जमसक्करभाजनग तयेते भगवद्रूपं विश्वं सदसदात्मकम् आत्मनोऽव्यतिरेकेण पश्यन्त्यो विचरन्नहि अव्याहतेष्टकतयः सुरसिद्धसाद्य गन्धर्वयक्षणकिन्नरनागलोकान् मुक्ताः सरन्ति मुनिचारणभूतनाथ विद्याधरद्विजगवाम्बुवनानि कामम् ते एकदानिमे सत्रम् उपजग्भुः यदुच्छया पितायमानं ऋषिभिः यजनाभे महात्मनः तादृष्ट्वा सूर्यसङ्कालान् भागवतान् नृपः यजमानोऽग्नयो विप्राः सर्व एव उपदस्तिरे विदेहस्थानभिप्रेत्य नारायणपरायणान् प्रीतः सम्पूजयां चक्रे आसनस्थान्यदार्गः तन्रोचमानान् स्वरुच ब्रह्मपुत्रापमान्नव पप्रच्छः परमप्रीतः कृष्णयावनतो नृपः विदेह उवाच मन्ये भगवतः साक्षात् पार्षदान्वो मधुद्विजः विष्णोर्भूतानि लोकानां पावनाय सरन्तिः दुर्लभो मानुषो देहगा देहिनां क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अत आत्यन्तिकं क्षेमं पृच्छामो भवतो नघाः संसारे स्पृञ्चनार्थोऽपि सत्सङ्गः शेवदर्णिणाः धर्मान् भागवतान् ब्रूत यदि न श्रुतये क्षमम् यैः प्रसन्नः प्रपन्नाय दास्यति आत्मानमप्यजद। श्रीनारद उवाच एवं ते निमीना पृष्टा वसुदेव महत्तमाः प्रतिपूज्या ब्रुवन् प्रीत्या सदसति ऋत्विजं नृपं कविर्वाच
मन्ये कुतश्चिद्वयमच्युतस्य पादाम्बुजोपासनमत्र नित्यम् उद्विग्नबुद्धेः असदात्मभावात् विश्वात्मना यत्र निवर्तते भीये एवै भगवता प्रोक्ता उपाया ह्यात्मलब्धये अञ्जः पुंसां विदुषां दिग्भागवतां हितान् या नास्तायनो राजन् न प्रमाद्येत्य करहिचित् धावन्निमील्य वा नेत्रेण स्खलेन् पतेति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुसृतस्वभावात् करोति यद्यत् सकलं परस्मै नारायणा इति समर्पयेत् वयं द्वितीयाभिनिवेशितस्यात् ईशानपेतस्य विपर्ययो स्मृतिः तन्नायादो बुध आभजे तं भक्त्यैकयेशं गुरुदेवतात्मा अविद्यमानोऽपि अवभाति द्वयोः ध्यातुर्दया स्वप्नमनोरथौ यदा तत्कर्म संकल्प विकल्पकं मनो अबुधो निरुध्यादभयं तदस्यात् शृण्वन् सुभद्राणृताङ्गपाणेः जन्मानि कर्माणि जयानि लोके गीतानि नामानि तदर्थकानि गायन् विलज्जो विचरेद असङ्गः एवं व्रतः स्वप्रिय नाम कीर्त्या जाता न रागो धृतचित्त उच्चैः असत्यतो रोदितिरौतिगायति उन्मादवन् नृत्यति लोकभाग्यगा कं वायुमग्निं सलिलं महींच ज्योतींषि सत्त्वानि दिशो द्रुमादि सरित् समुद्रांश्च हरे शरीरं यत्किञ्च भूतं प्रणमेदनन्यगा भक्तिः परेशानुभवो विरक्तिः अन्यत्र चैष त्रिक एककालः प्रपद्यमानस्य यथा शनस्युः दुष्टिः पुष्टिः क्षुदपायोऽनुघासम् इत्यच्युताङ्घ्रिं भजतो नवृत्या भक्तिर्विरक्तिः भगवत्प्रबोधतः भवन्ति वै भागवतस्य राजन् ततः परां शान्तिमुपैति साक्षात् राजोवाच यत् भागवतं ब्रूत यद्धर्मो यादृशो नृणां यदा जरति यद्ब्रूते लिङ्गैर्भगवत्प्रियः हरिरुवाच सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवती भगवत्यात्मनि एष भागवतोत्तमः ईश्वरे तद् अधीनेषु बालिशेषु द्विषत्सु च प्रेम मैत्री कृपा उपेक्षा यः करोति स मध्यमः अर्चायामेव हरये पूजां न श्रद्धये हते न तद्भक्तेषु च अन्येषु स भक्तः प्राकृतस्मृतः गृहीत्वापीन्द्रिये अर्थान् यो न द्वेष्टि न हृष्यति विष्णोः मायामिदं पश्यन् स वै भागवतोत्तमः देह इन्द्रिय प्राण मनोधियां यो जन्मापि अयक्षद् भय तर्षकृच्छ्रैः संसार धर्मैः अविमुख्यमानः स्मृत्या हरेर्भागवतः प्रदानः न कामकर्म बीजानां यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै भागवतोत्तमः न यस्य जन्म कर्मभ्यां न वर्णाश्रमजातिभिः सञ्जतेऽस्मिन्नहं भावो देहे वै स हरे प्रियः न यस्य स्वपर इति वित्तेषु आत्मनिवाबिदा सर्वभूतसमशान्तः स वै भागवतोत्तमः त्रिभुवन विभव हेतवेऽप्यकुण्ड स्मृतिरजितात्मसुरादिभिर्विमृग्यात् न चलति भगवत्पदारविन्दाल्लव निमिषार्धमपि यः वैष्णवाग्र्यः भगवत उरुविक्रमाग्रिशाखा नख मणिचन्द्रिकया निरस्ततापे हृदि कथमुपसीदता पुनः स प्रभवति चन्द्रैव उदितेऽर्कतापः विसृजति हृदयं न यस्य साक्षात् हरिरवशाभिहितोऽप्यगौगणाशः प्रणयरशनया धृताङ्घ्रिपद्मः स भवति भागवतः प्रदान उक्तः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।